ശ്രീമന് നാരായണീയം നാൽപ്പത്തിരണ്ടാം ദശകം ശകടാസുരവധം कदापि जन्मर्क्षदिने तव प्रभा निमन्त्रितज्ञातिवधू महीसुरा महानसस्त्वां सविध निधाय सा व्रजेश्वरी ततोऽभवत्राणनियुक्तबालकप्रभीति सङ्क्रन्दन सङ्कुलारवेः विमिश्रमश्रावि भवत्समीपतः परिस्फुटद्दारु चटच्चटारव ततस्तदाकर्णन सम्भ्रमश्रमप्रगम्बि वक्षो भवन्तमन्तर्दृशुः समन्दतो विनिष्पदद्दारुणदारुमध्यगम् शिशोरक किं किमभूदिति किम द्रुतम् प्रधाव्यनन्दपशुपाश्च समाश्वसन्नश्रुजलार्द्रलोचना कस्को नु कौतस्कुदयेष विस्मयो विशङ्कटै यच्छकटं विपाडितम् न कारणं किञ्चिदिगेदिदे स्थिता स्वनासिका दत्तकरास्त्वदीक्षकाः कुमारगस्यास्य पयोधरार्थिन प्ररोदने लोलपदाम्बुजागतं मया मया दृष्टमनो विपर्यगादितिशते पालकबालका जगु धिया तदा कुमारकाणामतिदुर्घटं वच भवत्प्रभावा विदुरैरितिरिदं मनागिवाशङ्क्यत दृष्टपूतनैः प्रवाळताम्रं किमिदं पदं क्षतं सरोजरम्यो नुकरौ विरोचितौ इति प्रसर्पत्करुणातरङ्गितास्त्वदङ्गमापस्पृशुरङ्गना जना हये सुतं देहि जगत्पते कृपातरङ्गपादा परिपादमध्य मे इति स्म सङ्गृह्य जातकण्डक किल हन्तुमागतः सुरारिरेवं भवता विहिंसित रजोऽपि नो दृष्टममुष्य तत्कथं सशुद्धसत्त्वे त्वयिलीनवान्ध्रुवम् प्रपूजितैस्तत्र तत्वा द्विजातिभिर्विशेषत्वा लम्भितमङ्गलाशिष व्रजन् निजयर्बाल्यरसै अर्विमोहयन् मरुत्पुराधीशरुजाञ्जघी किमे